अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाः एतद्दिवसीयोपाख्याने भवतां सर्वेषामपि स्वागतं व्याहरामि। महाकविमाघविरचितस्य शिशुपालवधमहाकाव्यस्य प्रथमे सर्गे रावणस्य बलपराक्रमं वर्णयन् नारदः पुनरप्याह परस्य मर्माविधमुज्झतां निजं द्विजिह्वतादोषमजिह्वगामिभिः तमिद्धमाराधयितुं सकर्णकैः कुलैर्न भेजे फणिनां भुजङ्गता। इद्धं प्रतापेन युक्तं प्रतापशालिनम् उग्रं क्रूरम् इत्यर्थः। इन्धी दीप्तौ इति धातोः कर्तरि तप्रत्यये कृते द्वितीया विभक्तौ इद्धम् इति रूपं भवति। इद्धं तं रावणम् आराधयितुं सेवितुं परस्य अन्यस्य इत्यर्थः स्वेतरस्य मर्माविधं मर्माणि विध्यति इति मर्मावित् तं मर्माविधम् इति रूपं भवति। मर्माणि हृदयादिस्थानानि इत्यर्थः। तानि स्थानानि विध्यति भिनत्ति नाशयति इत्यर्थे मर्माविद् इति रूपं भवति। तस्य द्वितीया विभक्तौ मर्माविधम् इति रूपं भवति। तं मर्माविधं निजं स्वीयं द्विजिह्वतादोषं द्विजिह्वता द्वौ जिह्वौ इति द्वौ जिह्वौ यस्य सः द्विजिह्वः तस्य भावः द्विजिह्वता। अन्यत्र द्विजिह्वता इति शब्दस्य पिशुनता इत्यर्थः। द्विजिह्वशब्देन सर्पाः गृह्यन्ते, तस्मात् सर्पेषु ये दोषाः भवन्ति दृष्टिहानिः विषत्वं विषकारित्वम् इत्यादि ते सर्वेपि अत्र द्विजिह्वताशब्देन ग्राह्याः। सर्पधर्माः सर्वेपि द्विजिह्वताशब्देन ग्राह्या भवन्ति। पैशुन्यमपि द्विजिह्वता धर्मः एव इति सङ्ग्राह्यः। एवं तादृशं परस्य मर्माविधम् अन्यस्य हृदयादिमर्मस्थलं नाशयितुं शीलं यस्य अस्ति तादृशं दोषयुक्तं स्वीयं निजं द्विजिह्वतां सर्पत्वं सर्पतारूपदोषम् उज्झतां त्यजताम् इत्यर्थः। त्यजतां फणिनां सर्पाणां गणैः कुलैः अर्थात् गणैः सर्पाणां गणैः सर्पाणां समूहैः तं रावणम् आराधयितुं तं इद्धं क्रूरं रावणम् आराधयितुं सेवितुं सकर्णकैः कर्णयुक्तैः। वस्तुतः ते सर्पाः चक्षुश्रवाः भवन्ति, चक्षुर्भ्यामेव ते श्रूयन्ते, तस्मादेव तेषां चक्षुश्रवत्वम् इति नाम। तथापि ते कर्णाभ्यां सह अभूवन् इत्यर्थः। सकर्णकाः अभवन्। सकर्णकैः तैः चक्षुश्रवस्त्वं तैः परित्यक्तम् इत्यर्थः। पुनश्च कीदृशम् इति चेत् पुनश्च कीदृशं सकर्णकैः तत्र तैः सर्पाणां कुलैः सर्पाणां वर्गैः भुजङ्गता सर्पता तावत् परित्यक्ता इत्यभिप्रायः। न भेजे न स्वीकृता इत्यर्थः। अर्थात् सर्पाः अपि सर्पत्वं परित्यज्य सकर्णकत्वं कर्णेन सहितत्वं समाप्नुवन्। किमर्थं? रावणं समाराधयितुं रावणं सेवितुं सर्पाः स्वीयं स्वभावम् अपि परित्यज्य तत्र तस्थुः तत्र अतिष्ठन् इत्यर्थः। तस्मिन् नियन्तरि अर्थात् रावणे सति खलैः खलत्वमपि सर्पैः सर्पत्वमपि विहाय वेषभावक्रियाभिः सौम्यत्वम् आश्रितम् इति तात्पर्यार्थः इति मल्लिनाथः अकथयत्। तदेव अत्रापि अवगन्तव्यम्। अत्र अजिह्वगामिभिः इति यदुक्तम् अजिह्वगामिभिः इति वस्तुतः सर्पाणां गतिः जिह्वा भवति, वक्रा भवति। अत्र अजिह्वगामिभिः अर्थात् वक्रत्वमपि तैः परित्यक्तम् इति अन्यदपि विशेषणम् अत्र अवगन्तव्यम्। एवं स्वभावमपि परित्यक्तम् इति तात्पर्यार्थः। अन्यत् सर्वं सुलभमस्ति।
अग्रे सरामः। तपेन वर्षाः शरदा हिमागमो वसन्तलक्ष्म्या शिशिरः समेत्य च प्रसूनक्लृप्तम् अथवा प्रसूनक्लृप्तिं दधतः सदर्तवः पुरेस्य वास्तव्यकुटुम्बितां ययुः इति। सदा अर्थात् नित्यं प्रसूनक्लृप्तिं पुष्पाणां फलानां च उत्पत्तिम् इति अभिप्रायः। पुष्पाणां फलानां च उत्पत्तिं यथाकालं तु एवं भवति यत् केषाञ्चन पुष्पाणां कस्याञ्चिदेव ऋतौ आविर्भावः, अन्येषाञ्च पुष्पाणाम् अन्यस्यामेव ऋतौ आविर्भावः। किन्तु तपेन ग्रीष्मऋतुना वर्षा ऋतुः, शरदृतुना हेमन्तऋतुः, वसन्तऋतुना सह शिशिरश्च ऋतुः समेत्य सङ्गमीभूय प्रसूनक्लृप्तं प्रसूनानि फलानि पुष्पाणि च इति वल्लभदेवाः आहुः। तस्मात् प्रसूनानां क्लृप्तिः समूहं सम्पत्तिम् इत्यर्थः। फलानां पुष्पाणां च सम्पत्तिं दधतः धारयन्तः ऋतवः, षड्ऋतवः सदा सर्वदा अपि अस्य रावणस्य पुरे नगरे वास्तव्यकुटुम्बितां तत्रैव वसन्तः तत्रैव निवसन्तः कुटुम्बभावं ययुः अप्राप्नुवन् इति अस्य श्लोकस्य अभिप्रायः। अनेन अस्य तात्पर्यं तु एवमस्ति यत् षडपि ऋतवः रावणस्य नगरे सर्वदा अपि निवसन्ति स्म इति अभिप्रायः। सर्वर्तु फलानि सर्वर्तु पुष्पाणि च रावणस्य नगरे प्राप्नुवन्ति स्म इत्यपि अस्य श्लोकस्य तात्पर्यार्थं भवति। अस्तु तावत् अन्यत् सर्वं स्पष्टमस्ति। अग्रे सरामः। अभीक्ष्णमुष्णैरपि तस्य सोष्मणः सुरेन्द्रबन्दीश्वसितानिलैर्यथा सचन्दनाम्भः कणकोमलैस्तथा वपुर्जलार्त्रा पवनैर्न निर्ववौ। ऊष्मणा सहितः, ऊष्मणा अर्थात् कामज्वरः, स्मरज्वरः एव ऊष्मा इति कथ्यते। तेन कामज्वरेण सहितस्य सोष्मणः तस्य रावणस्य वपुः शरीरम् अभीक्ष्णं भृशम् अत्यन्तम् उष्णैः इत्यर्थः। अत्यन्तम् उष्णैरपि सुरेन्द्रबन्दीश्वसितानिलैः, सुरेन्द्राणां देवतानां बन्द्यः याः हठात् या नारी हृता भविष्यति तस्याः नार्याः बन्दी इति नामधेयं भवति इति वल्लभदेवाः आहुः। हृता हठान्नारी बन्दी भण्यते इति। एवं सुराणां देवानां याः स्त्रियः आसन् ताः स्त्रियः हठात् तत्र रावणः अग्रहीत्, तस्मात् ताः स्त्रियः बन्द्यः अभूवन्। तेन सुरबन्दी सुरेन्द्रबन्दी इत्यत्र देवेन्द्राणां देवश्रेष्ठानां बन्दीकृताः स्त्रियः याः सन्ति तासां स्त्रीणां बन्दीनां श्वसितानिलैः निश्वासमारुतैः, निश्वासमारुतस्तु प्रायेण दुःखतप्तानां निश्वासमारुतस्तु सर्वदा उष्ण एव भवति। तस्मात् निश्वासानिलैः मारुतैः यथा निर्वृतं, यथा रावणस्य ज्वरः तत्रापि कामज्वरः बन्दीकृतानां सुरसुन्दरीणां निश्वासैः यथा निर्वृतं, यथा दूरीकृतं, तथा सचन्दनाम्भः कणकोमलैः चन्दनस्य उदकानि चन्दनमिश्रितां यदुदकम् अस्ति चन्दनमिश्रितोदकस्य कणैः कोमलैः मृदुभिः इत्यर्थः मार्दवयुक्तैः सचन्दनसलिलैः जलार्द्रापवनैः, जलार्द्रा अर्थात्
श्रीखण्डाम्बुयुतं वस्त्रं जलार्द्रेत्यभिधीयते इति वल्लभदेवाः आहुः। जलेन आर्द्रं जलार्द्रा स्यात् इति वैजयन्तीघोषकाराः आहुः इति मल्लिनाथः। वल्लभदेवानामेव अत्र व्याख्यानं सम्यक् प्रतिभाति। श्रीखण्डस्य यत् जलमस्ति श्रीखण्डाम्बु तद्युक्तम् इत्यर्थः। श्रीखण्डजलयुक्तं वस्त्रं जलार्द्रा इति कथ्यते। तज्जलार्द्रा पवनैः, जलार्द्राख्यवस्त्रस्य पवनैः, तेन वस्त्रेण निर्धूरमानपवनैः अपि न तथा निर्ववौ तादृशं न निर्वृतिं समाप्नोति स्म रावणः। अत्र तात्पर्यं तु एवं विद्यते, सन्तप्तस्य उष्णोपचारात् निर्वृतिः इति प्रस्तुतः अयं विषयः विरुद्धः, लोकविरुद्धः। यतोहि यः खलु ज्वरतप्तः तस्य कृते शीतलवस्त्रस्य प्रयोगः प्रायेण तावत् लोके क्रियते। अत्र तु शीतलवस्त्रप्रयोगेऽपि अपि च चन्दनाम्भःकणकोमलैः श्रीखण्डम् एव तावत् शीतलं भवति। तच्च श्रीखण्डं यदि चन्दनं यदि जलेन मिश्रितं भवति इति चेत् अतिशयशीतलं भवति। तादृश अतिशयशीतलयुक्तैः वायुभिः मारुतैः अपि रावणस्य कामज्वरः न तथा तृप्तिम् आयाति स्म यथा सुरेन्द्रबन्धयः अर्थात् देवतास्त्रियः, याः स्त्रियः अयं रावणः हठात् गृहीतवान्, तासां स्त्रीणां निःश्वासमारुतैः एव तस्य कामज्वरस्य उष्णता सन्तापशमनं प्राप्नोति स्म इति अभिप्रायः। तस्मात् सन्तप्तस्य उष्णोपचारादेव निर्वृतिः इति। मानिनश्च एतदेव अधिकं सुखं। यः खलु दर्पपुरुषः भवति, दर्पिष्ठः भवति, अभिमानी पुरुषः यो भवति, तस्य कृते एतदेव अधिकं सुखं। किं तावत् अधिकं सुखं प्रापयति तत्कृते इति चेत्, यत्तु नार्यः बद्धाः रुदन्ति, अनेन बद्धाः नार्यः यदा रुदन्ति, रोदनं कुर्वन्ति, तदा एव तस्य अत्यन्तं सुखं भवति। तस्मात् अत्रापि रावणेन याः नार्यः बन्दीकृताः आसन्, ताः नार्यः यदा रुरुदुः तदा सः निर्वृतिम् आनन्दं समाप्नोति स्म इति अस्य क्रौर्यम् अत्र अस्मिन् श्लोके प्रतिपादितम् इति। अन्यत् सर्वं सुलभमेव विद्यते इति उक्त्वा, एतावदेव उक्त्वा एतद्दिवसीयस्य उपाख्यानस्य मङ्गलं वितनोमि। धन्यवादाः।